ॐ गं गणपतये नमः इति आवाहन स्थापन सन्निधान सन्निरोधन दिग्बन्धन अवकुण्ठन तालत्रय धेनु पाश अङ्कुश नमस्कारमुद्राः प्रदर्श्य। ॐ गं गणपतये नमः इति पाद्यं समर्पयामि। ॐ गं गणपतये स्वधा इति अर्घ्यं समर्पयामि। ॐ गं गणपतये स्वाहा इति आचमनीयं समर्पयामि। ॐ गं गणपतये स्वाहा इति स्नानं समर्पयामि। स्नानानन्तरमाचमनं समर्पयामि। ॐ गं गणपतये नमः वस्त्रयज्ञोपवीत उत्तर्याभरणार्थम् अक्षतान् समर्पयामि। ॐ गं गणपतये नमः गन्धान् धारयामि। गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि। पुष्पैः पूजयामि। ॐ गं भवस्य देवस्य सुताय नमः। ॐ गं शर्वस्य देवस्य सुताय नमः। ॐ गं ईशानस्य देवस्य सुताय नमः। ॐ गं पशुपतेर्देवस्य सुताय नमः। ॐ गं उग्रस्य देवस्य सुताय नमः। ॐ गं रुद्रस्य देवस्य सुताय नमः। ॐ गं भीमस्य देवस्य सुताय नमः। ॐ गं महतोर्देवस्य सुताय नमः। ॐ गं सिद्धिविनायकस्वामिने नमः।